ஸ்ரீமன் நாராயணியம் தசகம் 49 பிருந்தாவன பிரவேசக கண்ணன் பிருந்தாவனத்திற்கு செல்லல். ஸ்ரீ ஹரையே நமக. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. பவத் பிரபாவா விதுராஹி கோபாஸ்தரு பிரபாதாதிகமத்ர கோஷ்டே அஹேதுமுத்பாத கணம் விஷங்க்ய பிரயாத்துமன்யத்ர மனோவிதேனுகு தத்ரோபணந்தாபித கோபவர்யக ஜகௌ பவத் பிரேரணயைவ நூனம் இதः பிரதீச்யாம் விபினம் மனோஜ்ஞம் பிருந்தாவனம் நாம விராஜதீதி बृहद्वनं तत्खलु नन्दमुख्याः विधाय गौष्ठीनमतक्षणेन त्वदन्वितत्वज्जननी निविष्ट गरिष्ठयानानुगता विचेलुः अनो मनोज्ञध्वनिधेनुपाली कुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायत मार्गदैर्घ्यं निरीक्ष्य वृन्दावनमीशनन्दत्प्रसूनकुन्दप्रमुखद्रुमौघम् अमोदताशाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम् नवाकनिर्व्यूढनिवासभेदेष्वशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाली विमिश्रितः पर्यगलोकतास्त्वम् अरालमार्गागतनिर्मलापामरालकूजाकृतनर्मलापां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाशतलोभनीयं मयूखमाला शबलं मणीनां विरिञ्च लोकस्पृशमुच्च शृङ्गैर्गिरिञ्च गोवर्धनमैक्षतास्त्वं समं ततो गोपकुमारकैस्त्वं समं ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यक कलिन्दजां रागवतीमिवैकां तथा विदेस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामोत कुमारकैस्त्वं समीरगेहाधिप पाहि रोगात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।